श्री गुरुगीता। ॐ अस्य श्री गुरुगीतास्तोत्रमाला मन्त्रस्य भगवान् सदाशिवऋषिः विराटछन्दः श्री गुरुपरमात्मा देवताहं बीजं सह शक्तिः सोऽहं कीलकं श्री गुरुकृपाप्रसाद सिद्ध्यर्थे जपे विनियोग। अथ प्रथमोऽध्याय। ॐ अचिन्त्यव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधारमूर्तये ब्रह्मणे नमः। ऋषय ऊचुः सुतसुतमहाप्राज्ञ निगमागमपारग गुरुस्वरूपम् अस्माकं ब्रूहि सर्वमलापहं यस्य श्रवणमात्रेण देहि दुःखाद्विमुच्यते। येन मार्गेण मुनयः सर्वज्ञत्वं प्रपेदिरे यत्प्राप्य न पुनर्याति नरः संसारबन्धनं तथाविधं परं तत्त्वं वक्तव्यमधुना त्वया। गुह्याद्गुह्यतमं सारं गुरुगीता विशेषतः त्वत्प्रसादाच्च श्रोतव्या तत्सर्वं ब्रूहि सूतनः इति सम्प्रार्थितः सूतो मुनिसङ्गैर्मुहुर्मुहुः कुतूहलेन महता प्रोवाच मधुरं वच। सूत उवाच शृणुध्वं मुनयः सर्वे श्रद्धया परया मुदा वदामि भवरोगग्निं गीतां मातृस्वरूपिणीं पुरा कैलासशिखरे सिद्धगन्धर्वसेविते। तत्र कल्पलतापुष्पमन्दिरे अत्यन्तसुन्दरे व्याघ्राजिने समासीनं सुखादिमुनिवन्दितं बोधयन्तं परं तत्त्वं मध्ये मुनिगणं क्वचित् प्रणम्रवदना शश्वन्नमस्कुर्वन्तमादरात् दृष्ट्वा विस्मयमापन्ना पार्वती परिपृच्छति। पार्वत्युवाच ॐ नमो देवदेवेश परात्पर जगद्गुरु त्वां नमस्कुर्वते भक्तया सुरासुरनरा सदा विधि विष्णु महेन्द्रार्धैर्वन्द्यः खलु सदा भवान् नमस्करोषि कस्मै त्वं नमस्काराश्रय किल। भगवन् सर्वधर्मज्ञ व्रतानां व्रतनायकं ब्रूहि मे कृपया शम्भो गुरुमाहात्म्यमुत्तमम् इति सम्प्रार्थितः शश्वन्महादेवो महेश्वरः आनन्दभरितः स्वान्ते पार्वतीमिदमब्रवीत्। श्रीमहादेव उवाच न वक्तव्यमिदं देवी रहस्यातिरहस्यकं न कस्यापि पुरा प्रोक्तं त्वद्भक्त्यर्थं वदामि ततमरूपासि देवी त्वं तस्तत्कथयामि ते। लोकोपकारकप्रश्नो केनापि कृतः पुरा यस्य देवी परा भक्ति यथा देवे तथा गुरु तस्यैते कथितार्यर्था प्रकाशन्ते महात्मनः। यस्य देवे परा भक्ति यथा देवे तथा गुरु तस्यैते कथितार्यर्था प्रकाशन्ते महात्मनः। यो गुरु स शिवः प्रोक्तो यः शिवः स गुरुस्मृतविकल्पं यस्तु कुर्वीत स नरो गुरुतल्पगवेदशास्त्रपुराणानि चेतिहासादिकानि च मन्त्रयन्त्रविद्यादीनि मोहनोच्चाटनादिकं शैवशाक्तगमादीनि अन्ये च बहवो मता अपभ्रंशा समस्तानां जीवानां भ्रान्तचेतसां जपस्तपोव्रतं तीर्थं यज्ञोदानं तथैव च गुरुतत्त्वम् अविज्ञाय सर्वं व्यर्थं भवेत्। रूढा विद्या जगन्माया देहश्चाज्ञानसम्भवविज्ञानं यत्प्रसादेन गुरुशब्देन कथ्यते देहि ब्रह्म भवेद्यस्मात् त्वत्कृपार्थं वदामि तत् सर्वपापविशुद्धात्मा श्रीगुरोः पादसेवनात् शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः गुरुपादोदकं सम्यक् संसारार्णवतारकम् अज्ञानमूलहरणं जन्मकर्मनिवारकं ज्ञानवैराग्यसिद्ध्यर्थं गुरुपादोदकं पिबेत्। स्वदेशिकस्यैव च नाम कीर्तनं भवेदनन्तस्य शिवस्य कीर्तनं स्वदेशिकस्यैव च नाम चिन्तनं भवेदनन्तस्य शिवस्य चिन्तनम्।
काशीक्षेत्रं निवासश्च जाह्नवीचरणोदकं गुरुविश्वेश्वरः साक्षात् तारकं ब्रह्मनिश्चय गुरुसेवा गया प्रोक्ता देहस्यादक्षयो वटतत्पादं विष्णुपादं स्यात् तत्र दत्तमनस्ततं गुरुवक्त्रे स्थितं ब्रह्म प्राप्यते तत्प्रसादतः गुरुर्ध्यानं सदा कुर्यात् पुरुषं स्वैरिणीं यथा स्वाश्रमं च स्वजातिं च स्वकीर्तिं पुष्टिवर्धनं एतत् सर्वं परित्यज्य गुरुमेव समाश्रयेत् गुरुवक्त्रे स्थिता विद्या गुरुभक्त्या च लभ्यते त्रैलोक्ये स्फुटवक्तारो देवर्षि पितृमानवः गुकारश्चान्धकारो हि रुकारस्तेज उच्यते अज्ञानग्रासकं ब्रह्म गुरुरेव न संशय गुकारश्चान्धकारस्तु रुकारस्तन्निरोधकृत अन्धकारविनाशित्वात् गुरुरित्यभिधीयते गुकारश्च गुणातीतो रूपातीतो रुकारकः गुणरूपविहीनत्वात् गुरुरित्यभिधीयते गुकारः प्रथमो वर्णो मायादिगुणभासकरुकारोऽस्ति परं ब्रह्म मायाभ्रान्तिविमोचकं सर्वश्रुतिशिरोरत्नविराजितपदाम्बुजं वेदान्तार्थप्रवक्तारं तस्मात् सम्पूजयेद्गुरुं सयस्य स्मरणमात्रेण ज्ञानमुत्पद्यते सहं सहैव सर्वसम्पत्ति तस्मात् सम्पूजयेद्गुरुं संसारवृक्षमारूढः पतन्ति नरकार्णवेऽस्तानुद्गरते सर्वान् तस्मै श्रीगुरुवे नमः एक एवोपरो बन्धुर्विषमे समुपस्थिते गुरु सकलधर्मात्मा तस्मै श्रीगुरुवे नमः भवारण्यप्रविष्टस्य दिग्मोहभ्रान्तचेतसः येन सन्दर्शितः पन्था तस्मै श्रीगुरवे नमः तापत्रयाग्नितप्तानाम् अशान्तप्राणिनां भुवि गुरुरेव परागङ्गा तस्मै श्रीगुरवे नमः सप्तसागरपर्यन्तं तीर्थस्नानफलं तु यत् गुरुपादपयोबिन्दो सहस्रांशेन तत्फलं शिवेरुष्टे गुरुस्त्राता गुरुरुष्टेन कश्चन लब्ध्वा तद्गुरुं सम्यग्गुरुमेव समाश्रयेत् गुकारं च गुणातीतं रूकारं रूपवर्जितं गुणातीतमरूपं च यो दद्यात् स गुरुः स्मृत अत्रिनेत्रः शिवः साक्षात् द्विबाहुश्च हरिस्मृत यो च प्रवदनो ब्रह्मा श्रीगुरु कथितः प्रिय देवकिन्नरगन्धर्वाः पितृयक्षास्तु तुम्बरूः मुनयोऽपि न जानन्ति गुरुशुश्रूषणे विधिं तार्किकाश्चान्दशास्त्रैव देवज्ञाः कर्मठा प्रिये लौकिकास्ते न जानन्ति गुरुतत्त्वं निराकुलं यज्ञिनोऽपि न मुक्ता स्युः न मुक्ता योगिनस्तथा तापसापि नो मुक्ता गुरुतत्त्वापरान्मुखाः न मुक्तास्तु गन्धर्वः पितृयक्षास्तु चारणा ऋषयसिद्धदेवाद्या गुरुसेवापराङ्मुखाः ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदि साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि गुरुपदिष्टमार्गेण मनःशुद्धिं तु कारयेत् अनित्यं सन्खण्डयेत् सर्वं यत्किञ्चिदात्मगोचरं किमत्र बहुनोक्तेन शास्त्रकोटिशतैरपि दुर्लभः चित्तविश्रान्तिः विना गुरुकृपां परां करुणाखड्गपातेन चित्वा पाशाष्टकं शिशो सम्यगानन्दजनकः सद्गुरुसोऽभिधीयते एवं श्रुत्वा महादेवी गुरुनिन्दां करोति असयाति नरकान् घोरान् यावच्चन्द्रदिवाकरो यावत् कल्पान्तको देहस्तावद्देवी गुरुं स्मरेत् गुरुलोपो न कर्तव्यः स्वच्छन्दो यदि वा भवेत् अहङ्कारेण न वक्तव्यं प्रज्ञशिष्ये कदाचन गुरुरग्रे न वक्तव्यम् असत्यं तु कदाचन गुरुं त्रं कृत्य अहं कृत्य गुरुसान्निध्यभाषण अरण्ये निर्जले देशे सम्भवेद् ब्रह्मराक्षस अद्वैतं भावे नित्यं सर्वावस्थासु सर्वदा कदाचिदपि नो कुर्यादद्वैतं गुरुसन्निधौ दृश्यविस्मृतिपर्यन्तं कुर्याद् गुरुपदार्चनं तादृशस्यैव कैवल्यं न च तद्व्यतिरेकिणः अपि सम्पूर्णतत्त्वज्ञ गुरुत्यागी भवेद्यदा भवत्येव हि तस्यान्तकाले विक्षपमुत्कटं गुरो सति स्वयं देवी परेषां तु कदाचन उपदेशं नैव कुर्यात् तदा चेद्राक्षसो भवेत् न गुरुराश्रमे कुर्यात् दुष्पानं परिसर्पणं दीक्षाव्याख्या प्रभुत्वादि
गुरुराज्ञां न कारयेत् नोपाश्रमं च पर्यङ्कं न च पादप्रसारणं नाङ्गभोगादिकं कुर्यान्न लीलामपरामपि गुरूणां सदसद्वापि यदुक्तं तन्न लङ्घयेत् कुर्वाणाज्ञां दिवारात्रो दासवन्निवसेत् गुरो दत्तं न गुरुर्द्रव्यम् उपभुञ्जित् कर्हिचित् दत्तं च रङ्कवदग्राह्यं प्राणोपेतेन लभ्यते पादुकाशयनशय्यादि गुरूणां यद्भिष्टितं नमस्कुर्वीत् तत्सर्वं पादाभ्यां न स्पर्शेत् क्वचित् गच्छतः पृष्ठतो गच्छेत् गुरुछायां न लङ्घयेत् नोल्बणं धारयेत् द्वेषं नालङ्कारांस्ततोल्बणान् गुरुनिन्दाकरं दृष्ट्वा धावयेदथवा सुयेत् स्थानं वादुत्परित्याजं जिह्वाच्छेदाक्षमो यदि मुनिभिः पन्नर्कैर्वापि सूरैर्वा शापितो यदि कालमृत्युभयाद्वापि गुरुसन्त्राति पार्वती विजानन्ति महावाक्यं गुरुचरणसेवया ते वै सन्न्यासिनः प्रोक्ता इतरे वेषधारिणः नित्यं ब्रह्मनिराकारं निर्गुणं बोधयेत् परं भासयन् ब्रह्मभावं च दीपो दीपान्तरं यथा गुरुप्रसादतः स्वात्मन्यात्मरामनिरीक्षणात् समतामुक्तिमार्गेण स्वात्मज्ञानं प्रवर्तते स्फटिके स्फाटिकं रूपं दर्पणे दर्पणो यथा तथात्मनि चिदाकारम् आनन्दं सौमित्युत अङ्गुष्ठमात्रं पुरुषं ध्याये च चिन्मयं हृदये तत्र स्फुरति यो भावः शृणु तत्कथयामि ते अजोऽहमहमरोऽहं च अनादिनिधनोऽहम् अविकारचिदानन्दो महतो महान् अपूर्वं परं नित्यं स्वयं ज्योतिर्निरामयं वीर्यं परमाकाशं ध्रुवमानन्दमव्ययमगोचरं तथागम्यं नामरूपविवर्जितं निःशब्दं तु विजानीयात् स्वभावात् ब्रह्म पार्वती यथा गन्धस्वभावत्वं कर्पूरकुसुमादिषुषितोष्णस्वभावत्वं तथा ब्रह्मणि शाश्वतं यथा निजस्वभावेन कुण्डलकटकादय सुवर्णत्वेन तिष्ठन्ति तथाहं ब्रह्म शाश्वतं स्वयं तथाविधो भूत्वा स्थातव्यं यत्र कुत्रचित् कीटो भृङ्ग एव ध्यानात् यथा भवति तादृशः गुरुर्ध्यानेनैव नित्यं देहि ब्रह्ममयो भवेत् स्थितश्चेत्र कुत्रापि मुक्तोऽसौ नात्र संशय ज्ञानं वैराग्यम् ऐश्वर्यं यशः श्रीसमुदारतं षड्गुणैश्वर्युक्तो हि भगवान् श्रीगुरुप्रिय गुरुशिवो गुरुदेवो गुरुबन्धुशरीरिणां गुरुरात्मा गुरुजीवो गुरुरन्यः न विद्यते एकाकी निःस्पृहः शान्तश्चिन्तासूयादिवर्जितः बाल्यभावेन यो भाति ब्रह्मज्ञानी स उच्यते न सुखं वेदशास्त्रेषु न सुखं मन्त्रयन्त्रके गुरुप्रसादादन्यत्र सुखं नास्ति महीतले चार्वाकवैष्णवमते सुखं प्रभाकरे नहि गुरुपादान्तिके यद्वत् सुखं वेदान्तसम्मतं न तत्सुखं सुरेन्द्रस्य न सुखं चक्रवर्तिनां यत्सुखं वितरागस्य मुनेरेकान्तवासिनः नित्यं ब्रह्मरसं पीत्वा तृप्तो यः परमात्मनीन्द्रं च मन्यते रङ्कं नृपाणां तत्र का कथा यतः परं कैवल्यं गुरुमार्गेण वै भवेत् गुरुभक्तिरतिः कार्या सर्वदा मोक्षकाङ्क्षिभिः एक एवाद्वितीयोऽहं गुरुवाक्येन निश्चितः एवमभ्यस्यता नित्यं न सेव्यं वै वनान्तरम् अभ्यासां निमिषेणेव समाधिमधिगच्छति आजन्मजनितं पापं तत्क्षणादेव नश्यति गुरुविष्णुः सत्त्वमयो राजश्च चतुराननतां स्वरुद्ररूपेण सृजत्यवतिहन्ति च तस्यावलोकनं प्राप्य सर्वसङ्गविवर्जितः एकाकी निःस्पृहः शान्तस्तातव्यं तत्प्रसादतः सर्वज्ञपदमित्याहुर्देहि सर्वमयो भुवि सदानन्द सदा शान्तो रमते यत्र कुत्रचित् यत्रैव तिष्ठते सोऽपि सदेशः पुण्यभाजन मुक्तस्य लक्षणं देवि तवाग्रे कथितं मया दप्यदितानिग्मा षडङ्गागमा प्रियाध्यात्मादीनि शास्त्राणि ज्ञानं नास्ति गुरुं विना शिवपूजारतो वापि विष्णुपूजारतो अथवा गुरुतत्त्वविहीनश्चेत् तत्सर्वं व्यर्थमेव हि सर्वं स्यात् सफलं कर्म गुरुदीक्षाप्रभावतः गुरुलाभात् सर्वलाभो गुरुहीनस्तु बाली तस्मात् सर्वप्रयत्नेन सर्वसङ्गविवर्जितः विहाय शास्त्रजालानि गुरुमेव समाश्रयेत् ज्ञानहीनो गुरुत्याज्यो मिथ्यावादे विडम्बकः सः विश्रान्तिं न जानाति परशान्तिं करोति किं शीलायाः किं परं ज्ञानं शीलासङ्गप्रतारणे स्वयं तर्तु न जानाति परं निस्तारयेत् कथं न वन्दनीयास्ते कष्टं दर्शनात् भ्रान्तिकारका वर्जयेत्तान् गुरुन् दूरे धीरानेव समाश्रयेत् पाखण्डिनः पाप्रता नास्तिका भेदबुद्धयः
स्त्रीलंपटा दुराचारा कृतज्ञापकवृत्तय क्रमभ्रष्टा क्षमनष्टा निन्दतर्केशवादिनः कामिनः क्रोधिनश्चैव हिंसा षण्डा शठास्तथा ज्ञानलुप्तान् कर्तव्या महापापास्तथा प्रियेभ्यो भिन्नो गुरुसेवो एकभक्तिविचार्य च सत्यं सत्यं पुनः सत्यं धर्मसारं मयोदितं गुरुगीता समं स्तोत्रं नास्ति तत्त्वं गुरोपरम् अनेन यद्भवेत् कार्यं तद्वदामि तव प्रिये लोकोपकारकः प्रश्नो न केनापि कृतः लोकोपकारकं देवी लौकिकं तु विवर्जयेत् अनेन यद्भवेत् कार्यं तद्वदामि तव प्रिये लोकोपकारकं देवी लौकिकं तु विवर्जयेत् लौकिकाद्वर्मतो याति ज्ञानहीनो भवार्णवे ज्ञानभावे च यत्सर्वं कर्म निष्कर्म साम्यति इमां तु भक्तिभावेन पठेद्वै शृणुयादपि लिखित्वा यत्प्रसादेन तत्सर्वं फलमश्नुते गुरुगीतामिमां देवी हृदि नित्यं विभावय महाव्याधिगतेर्दुःखे सर्वदा प्रजपेन्मुदा गुरुगीताक्षरे एकैकं मन्त्रराजमिदं प्रियन्ने च विविधा मन्त्राः कालं नार्हन्ति षोडशीम् अनन्तफलमाप्नोति गुरुगीता जपेन तु सर्वपापहरा देवी सर्वदारिद्र्यनाशिनी अकालमृत्युहन्त्री च सर्वसङ्कटनाशिनी अक्षराक्षसभूतादि चोरव्याघ्रविघातिनि सर्वोपद्रव कुष्ठादि दुष्टदोषनिवारिणि यत्फलं गुरुसान्निध्यात् तत्फलं पठनात् भवेत् महाव्याधिहरा सर्वविभूते सिद्धिदा भवेत् अथवा मोहने वस्य स्वयमेव जपेत् सदा मोहनं सर्वभूतानां बन्धमोक्षकरं परं देवाराज्ञां प्रियकरं राजानं वस्मानयेत् मुखस्तम्भकरं चैव गुणानां च विवर्धनं दुष्कर्मनाशनं चैव तथा सत्कर्मसिद्धिदम् असिद्धं साधयेत् कार्यं नवग्रहभयापहं दुःस्वप्ननाशनं चैव सुस्वप्नफलदायकं मोहशान्तिकरं चैव बन्धमोक्षकरं परं स्वरूपज्ञाननिलयं गीताशास्त्रमिदं शिवेयं यं चिन्तयते कामं तं प्राप्नोति निश्चयं नित्यं सौभाग्यदं पुण्यं तापत्रयकुलापहं सर्वशान्तिकरं नित्यं तथा वन्द्या सुपुत्रदम् अवैधव्यं करं स्त्रीणां सौभाग्यस्य विवर्धनम् आयुरारोग्यम् ऐश्वर्यं पुत्रपौत्रप्रवर्धनं निष्कामजापि विधवा पठेन्मोक्षम् अवाप्नुयात् अवैधव्यं सकामा तु लभते चान्यजन्मनि सर्वदुःखभयं विघ्नं नाशयेत्तापहारकं सर्वपापप्रशमनं धर्मकामार्थं मोक्षदं यं चिन्तयते कामं तं प्राप्नोति निश्चितं लिखित्वा भुजे अद्यस्तु मोक्षश्रियमवाप्नुयात् गुरुभक्तिर्विशेषेण जायते हृदि सर्वदा जपन्ति शाक्ता सौराच्य गणपत्या च वैष्णवा शैवाः पशुपता सर्वे सत्यं सत्यं न संशय जपं हीनासनं कुर्वन् हीनकर्मफलप्रदं गुरुगीतां प्रयाणे वा सङ्ग्रामे रिपुसङ्कटे जपनजयमवाप्नोति मरणे मुक्तिदायिका सर्वकर्माणि सिद्ध्यन्ति गुरुपुत्रेण संशय गुरुमन्त्रो मुखे यस्य तस्य सिद्ध्यन्ति नान्यथा दीक्षया सर्वकर्माणि सिद्ध्यन्ति गुरुपुत्रके बहुमूलविनाशाय चाष्टपाशनिवृत्तये गुरुगीताम्बसि स्नानं तत्त्वज्ञः कुरुते सदा सर्वशुद्धः पवित्रोऽसौ स्वभावाद्यत्र तिष्ठति तत्र देवगणाः सर्वे क्षेत्रपीठे चरन्ति च आसनस्थाशयना वा गच्छन्ति तिष्ठन्तोऽपि वा अश्वारूढा गजारूढा सुसुप्ता जाग्रतोऽपि वा शुचिभूता ज्ञानवन्तो गुरुगीतां जपन्ति ये तेषां दर्शनसंस्पर्शात् पुनर्जन्म न विद्यते कुशदुर्वासने देवी आसने शुभकम्बले उपविश्य ततो देवी जपेदेकाग्रमानसः शुक्लं सर्वत्र वै प्रोक्तं वस्ये रक्तासनं प्रिय पद्मासने जपे नित्यं शान्तिवश्यकरं परं वस्त्रासने च दारिद्र्यं पाषाणे रोगसम्भवमेदिन्यां दुःखमाप्नोति काष्ठे भवति निष्फलं कृष्णाजिने ज्ञानसिद्धि मोक्षश्रीव्याघ्रचर्मणि कुशासने ज्ञानसिद्धि सर्वसिद्धिस्तु कम्बले आग्नेयाकर्षणं चैव वायव्यां शत्रुनाशनं नैऋत्यां दर्शनं चैव ईशान्यां ज्ञानमेव च उदम्मुखः शान्तिजाप्ये वश्ये पूर्वमुखस्तथा मे तु मरणं प्रोक्तं पश्चिमे च धनागमः अथ काम्यजपस्थानं कथयामि वरानने सागरान्ते सरितीरे तीर्थे हरिहरालये शक्तिदेवालये गोष्ठे सर्वदेवालये शुभे वटस्य धात्रा मूले वा मठे वन्द्रावने तथा पवित्रे निर्मले देशे नित्यानुष्ठानतोऽपि वा निर्वेदनेन मौनेन जपमेतत् समारभेत् जापेन जयमपाप्नोति जपसिद्धिं फलं तथा हीनकर्म तत्सर्वं गर्हितस्थानमेव च श्मशाने बिल्वमूले वा वटमूलान्तिके तथा सिद्ध्यन्ति कानके मूले च्युतवृक्षस्य सन्निधौ आकल्पजन्मकोटीनां यज्ञव्रततपः क्रियाताः सर्वा सफला देवी गुरुसन्तोषमात्रतः मन्दभाग्याय सक्ता च ये जनानानुमन्वते गुरुसेवासु विमुखाः पच्यन्ते
ते नरकेषु च विद्याधनं बलं चैव तेषां भाग्यं निरर्थकम् येषां गुरुकृपा नास्ति अधो गच्छन्ति पार्वती धन्या माता पिता धन्यो गोत्रं धन्यं कुलोद्भव धन्या च वसुधा देवी यत्र सद्गुरुभक्तत शरीरमिन्द्रियं प्राणं च अर्थस्वजनबन्धुतां मातृकुलं पितृकुलं गुरुरेव न संशय गुरुर्देवो गुरुर्धर्मो गुरोनिष्ठा परं तपः गुरोः परतरं नास्ति त्रिवारं कथयामि ते समुद्रे वै यथा तोयं क्षीरे क्षीरघृतं घृतं बिन्ने कुम्भे यथा आकाशं तथात्मा परमात्मनि तथैव ज्ञानवान् जीव परमात्मनि सर्वदा एकेन रमते ज्ञानी यत्र कुत्र दिवानिशं गुरुसन्तोषणादेव मुक्तो भवति पार्वती तैव ज्ञानवान् जीव परमात्मनि सर्वदा ऐक्येन रमते ज्ञानी यत्र कुत्र दिवानिशो गुरुसन्तोषणादेव मुक्तो भवति पार्वती अणिमादिषु भोक्तृत्व कृपया देवी साम्येन रमते ज्ञानी दिवावाय दिवानिशि एवं विदो महामौनि त्रैलोक्यसमतां व्रजेत् आवह परं तीर्थम् अन्यतीर्थं निरर्थकं सर्वतीर्थमयं देवी श्रीगुरुश्चरणाम्बुजं कन्याभोगरता मन्दः स्वकान्तायाः पराङ्मुखा अतः परं मया देवी कथितन्न मम प्रिये भक्ते वञ्चके दूर्ते पाखण्डे नास्तिकादिषु मनसापि न वक्तव्या गुरुगीता कदाचन गुरुवो बहवः सन्ति शिष्यवित्तापहारकाः तमेकं दुर्लभं मन्ये शिष्यहर्तापहारकं चातुर्यवान् विवेकी च आध्यात्मज्ञानवान् शुचिमानसं निर्मलं यस्य गुरुत्वं तस्य शोभते गुरुवो निर्मलाः शान्ता साधवो मितभाषिणः कामक्रोधविनिर्मुक्ता सदाचारा जितेन्द्रियाः शुचकादिप्रभेदेन गुरुवो बहुधा स्मरता स्वयं सम्यक् परीक्षात् तत्त्वनिष्ठं भजेत् सुधिवर्णजालमिदं तद्वद्बाह्यशास्त्रं तु लौकिकं यस्मिन् देवी समभ्यस्तं स गुरुसूचकस्मृतवर्णाश्रमोचितां विद्यां धर्माधर्मविदायिनीं प्रवक्तारं गुरुं विद्विवाचकस्त्विति पार्वती पञ्चाक्षरादिमन्त्राणाम् उपदेष्टा तु पार्वती स गुरुर्बोधको भूयादुभूयरयमुत्तमः मोहमारणवश्यादि तुच्छमन्त्रोपदर्शिनं निषिद्धगुरुरित्याहुः पण्डितास्तत्त्वदर्शिना नित्यमिति निर्दिश्य संसारे सङ्क्रालयं वैराग्यपदर्शी यः स गुरुर्विहितप्रिये तत्त्वमस्यादिवाक्यानाम् उपदेष्टा तु पार्वती कारणाख्यो गुरुः प्रोक्तो भवरोगनिवारक सर्वसन्देहसन्दोहनिर्मूलनविचक्षण जन्ममृत्युभयोग्नो यः स गुरुपरमो मत बहुजन्मकृतात् पुण्यात् लभ्यते सौ महागुरु लब्ध्वा पुनर्याति शिष्य संसारबन्धनम् एवं बहुविधा लोके गुरवः सन्ति पार्वती तेषु सर्वप्रयत्नेन सेव्यो हि परमो गुरु पार्वत्युवाच स्वयं मुढा मृत्युभीता सुकृता द्विरतिं गता देवान्निषिद्ध गुरुगायदि तेषां तु का गतिः श्रीमहादेव उवाच निषिद्धगुरुशिष्यस्तु दुष्टसङ्कल्पदूषितब्रह्मप्रलयपर्यन्तं न पुनर्याति मर्त्यतां शृणु तत्त्वमिदं देवी यदा स्याद्विरतो नरः तदा सावधिकारीति प्रोच्यते श्रुतमस्तकै अखण्डैकरसं ब्रह्म नित्यमुक्तं निरामयं स्वस्मिन् सन्दर्शितं येन स भविष्यस्य देशिकः जलानां सागरो राजा यथा भवति पार्वती गुरूणां तत्र सर्वेषां राजायं परमो गुरुमोहादिरहितः शान्तो नित्यतृप्तो निराशय तृणकृतब्रह्मविष्णुवैभवो परमो गुरुः सर्वकालविदेशेषु स्वतन्त्रनिश्चलसुखी अखण्डैकरसास्वादतृप्तो हि परमो गुरुद्वैताद्वैतविनिर्मुक्तस्वानुभूतिप्रकाशवान् अज्ञानान्ततमच्चेता सर्वज्ञः परमो गुरु यस्य दर्शनमात्रेण मनस्यात् प्रसन्नता स्वयं भूयाद्युति शान्ति स भवेत् परमो गुरु स्वशरीरं स्वं पश्यन् तथा स्वात्मानमद्वयं यः स्त्रीकनकमोहग्नः स भवेत् परमो गुरु मौनी वाग्मीति तत्त्वज्ञो द्विधा ब्रूशृणु पार्वती न कश्चिन्मौनिना लाभे लोकेऽस्मिन् भवति प्रिये वाग्मी तु कटसंसारसागरतरणक्षम यतोऽसौ संशयश्चेत्ता शास्त्रयुक्तानुभूतिभिः गुरुनाम जपादेवी बहुजन्मार्जितान्यपि पापानि विलयं यान्ति नास्ति सन्देहमण्वपि कुलं धनं बलं शास्त्रं बान्धवः सोदराय मे मरणेनोपि युज्यन्ते गुरुरेको हितारकः कुलमेव पवित्रं स्यात् सत्यं स गुरुसेवया तृप्ता स्युष्कला देवा ब्रह्माद्या गुरुदर्पणात्
स्वरूपज्ञानशून्येन कृतमप्यकृतं भवेत् तपोजपादिकं देवी सकलं बालजल्पवतः न जानन्ति परं तत्त्वं गुरुदीक्षापराङ्मुखाः भ्रान्तापशुमारेत्ते स्वपरिज्ञानवर्जिताः तस्मात् कैवल्यसिद्ध्यर्थं गुरुमेव भजेत् प्रियगुरुं विना न जानन्ति मूढास्तत्परं पदं विद्यते हृदयग्रन्थि छिद्यन्ते सर्वसंशया क्षीयन्ते सर्वकर्माणि गुरुकरुणया शिवे कृताया गुरुभक्तेस्तु वेदशास्त्रानुसारतमुच्यते पातकाद् घोरात् गुरुभक्तो विशेषतः दुस्सङ्गं च परित्यज्य पापकर्म परित्यजेत् चित्तचिह्नमिदं यस्य तस्य दीक्षा विधीयते चित्तत्यागनियुक्तश्च क्रोधगर्वविवर्जितः द्वैतभावपरित्यागी तस्य दीक्षा विधीयते एतल्लक्षणि संयुक्तं सर्वभूतहितेरतं निर्मलं जीवितं यस्य तस्य दीक्षा विधीयते अत्यन्तचित्पकवस्य श्रद्धाभक्तियुतस्य च प्रवक्तव्यमिदं देवी महात्मप्रीतये सदा सत्कर्मपरिपाकाच्च चित्तशुद्धस्य धीमतः साधकस्यैव वक्तव्या गुरुगीता प्रयत्नतः नास्तिकाय कृतज्ञाय दाम्भिकाय शठाय च भक्ताय विभक्ताय न वाच्येयं कदाचन स्त्रीलोलुपाय मूर्खाय कामोपहच्चेतसे निन्दकाय न वक्तव्या गुरुगीता स्वभावतः गुरु एकाक्षरपदातारं यो गुरुर्नैव मन्यते स्वान्योनिशतं गत्वा चाण्डालेष्वपि जायते गुरुत्यागाद् भवेन्मृत्युमन्त्रत्यागात् दरिद्रता गुरुमन्त्रपरित्यागी रौरवं नरकं व्रजेत् शिवक्रोधात् गुरुस्राता गुरुक्रोधात् शिवो नहि तस्मात् सर्वप्रयत्नेन गुरुराज्ञां न लङ्घयेत् सप्तकोटिमहामन्त्रात् चित्तविभ्रंशकारकः एक एव महामन्त्रो गुरुरित्यक्षरद्वयं न मृषा स्याद्यं देवी मदुक्तिः सत्यरूपिणी गुरुगीता समं स्तोत्रं नास्ति नास्ति महीतले गुरुगीतामिमां देवी भवदुःखविनाशिनीं गुरुदीक्षाविहीनस्य पुरतो न पठेत् क्वचित् रहस्यमत्यन्तरहस्यमेतन्न पापी न लभ्यमिदं महेश्वरि अनेकजन्मार्जितपुण्यपाकात् गुरोस्तु तत्त्वं लभते मनुष्यः सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः गुरुपादोदकं पीत्वा शेषं शिरसि धारयन् गुरुपादोदकं पानं गुरुरुच्छिष्टभोजनं गुरुमूर्ते सदा ध्यानं गुरुर्नाम्नः सदा जप गुरुरेको जगत्सर्वं ब्रह्म विष्णु शिवात्मकं गुरुपरतरं नास्ति तस्मात् सम्पूजयेत् गुरुं ज्ञानं विना मुक्तिपदं लभ्यते गुरुभक्तितः गुरुसमानतो नान्यत् साधनं गुरुमार्गिणां गुरुकृपाप्रसादेन ब्रह्म विष्णु शिवादय सामर्थ्यं भजन् सर्वे सृष्टिस्थित्यन्तकर्मणि मन्त्रराजमिदं देवी गुरुत्यक्षरद्वयं स्मृतिवेदपुराणानां सारमेव न संशय यस्य प्रसादादहमेव सर्वं मयेव